ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य चतुर्थः पाठः। चतुर्थः अकारान्तः पुल्लिङ्गः चतुर्थशब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। चतुर्थः विशेषणं पाठः विशेष्यः। चतुर्णां पूरणः चतुर्थः। चौथा पाठ। दानशीलः शार्दूलः। दानशीलः अकारान्तः पुल्लिङ्गः दानशीलशब्दः प्रथमा विभक्तिः एकवचनं। शार्दूलः अकारान्तः पुल्लिङ्गः शार्दूलशब्दः प्रथमा विभक्तिः एकवचनं। दानशीलः विशेषणं शार्दूलः विशेष्यः। दानं शीलं यस्य सः दानशीलः। दानशील बाघ। आसीत् दक्षिणारण्ये कोऽपि जराग्रस्तः शार्दूलः। आसीत् असभुवि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। दक्षिणारण्ये अकारान्तः पुल्लिङ्गः दक्षिणारण्यशब्दः सप्तमे विभक्तिः एकवचनं। कः सर्वनामपुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनं। अपि अव्ययः। जराग्रस्तः अकारान्तः पुल्लिङ्गः जराग्रस्तशब्दः प्रथमा विभक्तिः एकवचनं। शार्दूलः अकारान्तः पुल्लिङ्गः शार्दूलशब्दः प्रथमा विभक्तिः एकवचनं। कः विशेषणं जराग्रस्तः विशेषणं शार्दूलः विशेष्यः। जीर्यति अनया इति जरा। जरया ग्रस्तः जराग्रस्तः। दक्षिणारण्य में कोई बुढ़ापे से पीड़ित बाघ था। गलितास्तस्य नखराः दन्ताश्च। गलिताः अकारान्तः पुल्लिङ्गः गलितशब्दः प्रथमा विभक्तिः बहुवचनं। तस्य सर्वनामपुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं। नखराः अकारान्तः पुल्लिङ्गः नखरशब्दः प्रथमा विभक्तिः बहुवचनं। दन्ताः अकारान्तः पुल्लिङ्गः दन्तशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः। गलिताः विशेषणं नखराः दन्ताः विशेष्यौ। उसके नाखून और दांत गले हुए थे। धावनेऽप्यक्षमः स न शक्नोत् एकमपि मृगं हन्तुम्। धावने अकारान्तः नपुंसकलिङ्ग धावनशब्दः सप्तमे विभक्तिः एकवचनं। अपि अव्ययः। अक्षमः अकारान्तः पुल्लिङ्गः अक्षमशब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। न अव्ययः। अशक्नोत् शक्लरि शक्तौ धातुः लङ् लकार प्रथमपुरुषः एकवचनं। एकं सर्वनामपुल्लिङ्ग एकशब्दः द्वितीया विभक्तिः एकवचनं। अपि अव्ययः। मृगम् अकारान्तः पुल्लिङ्गः मृगशब्दः द्वितीया विभक्तिः एकवचनं। हन्तुम् अव्ययः। एकं विशेषणं मृगं विशेष्यः। दौड़ने में भी असमर्थ वह एक भी पशु को मार नहीं सका। तेन क्षुधितः सः इतस्ततोरन्ये विचरन् दैवादलभत सुवर्णकङ्कणम्। तेन सर्वनाम नपुंसकलिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं। क्षुधितः अकारान्तः पुल्लिङ्गः क्षुधितशब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। इतस्ततः अव्ययः। अरण्ये अकारान्तः नपुंसकलिङ्ग अरण्यशब्दः सप्तमे विभक्तिः एकवचनं। विचरन् तकारान्तः पुल्लिङ्गः विचरत् शब्दः प्रथमा विभक्तिः एकवचनं। दैवात् अकारान्तः नपुंसकलिङ्ग दैवशब्दः पंचमे विभक्तिः एकवचनम्। अलभत दुलभश् प्राप्तो धातुः लङ् लकार प्रथमपुरुषः एकवचनं।
सुवर्णकङ्कणम् अकारान्तः नपुंसकलिङ्ग सुवर्णकङ्कणशब्दः प्रथमा विभक्तिः एकवचनं। सुवर्णकङ्कणम् अकारान्तः नपुंसकलिङ्ग सुवर्णकङ्कणशब्दः द्वितीया विभक्तिः एकवचनं। सुवर्णस्य कंकणम सुवर्णकंकणम, उससे भूखा वह इधर उधर जंगल में विचरता हुआ भाग्य से सोने के कंकण को पाया। तत् गृहीत्वा सो चिंतयत, तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं। गृहीत्वा अव्ययः, सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनम्। अचिंतयत चिति संज्ञाने धातुः लङ् लकार प्रथम पुरुषः एकवचनम्। उसको लेकर वह सोचा। अहो भाग्येनेतत् प्राप्तम्, अहो अव्ययः भाग्येन, अकारान्तः नपुंसकलिंग भाग्य शब्दः तृतीया विभक्तिः एकवचनम्। एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। प्राप्तम् अकारान्तः नपुंसकलिंग प्राप्त शब्दः प्रथमा विभक्तिः एकवचनम्। ओहो, यह भाग्य से प्राप्त किया गया। अनेन वंचयामि कंचिल लोभाकृष्टं नरम भक्षयामि च इति। अनेन सर्वनाम नपुंसकलिंग इदं शब्दः तृतीया विभक्तिः एकवचनं। वंचयामि वंचु प्रलम्भने धातुः लट् लकार उत्तम पुरुषः एकवचनं। कंचित् अव्ययः लोभाकृष्टम् अकारान्तः पुल्लिङ्गः लोभाकृष्ट शब्दः द्वितीया विभक्तिः एकवचनं। नरम अकारान्तः पुल्लिङ्गः नरशब्दः द्वितीया विभक्तिः एकवचनं। भक्षयामि भक्ष अदने धातुः लट् लकार उत्तम पुरुषः एकवचनं। च अव्ययः इति अव्ययः। कंचित् विशेषणं लोभाकृष्टं विशेषणं नरम विशेष्यः। इससे किसी लोभाकृष्ट मनुष्य को ठगता हूँ और खाता हूँ। लोभे न आकृष्टः लोभाकृष्टः तम लोभाकृष्टम्। ततः सः तडागस्य तीरे स्नातः कुशहस्तः सन् अवदत्। ततः अव्ययः, सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं। तडागस्य अकारान्तः पुल्लिंगः तडाग शब्दः षष्ठी विभक्तिः एकवचनं। तीरे अकारान्तः नपुंसकलिंग तीर शब्दः सप्तमी विभक्तिः एकवचनं। स्नातः अकारान्तः पुल्लिंगः स्नात शब्दः प्रथमा विभक्तिः एकवचनं। कुशहस्तः अकारान्तः पुल्लिंगः कुशहस्त शब्दः प्रथमा विभक्तिः एकवचनं। सन् तकारान्तः पुल्लिंगः सत् शब्दः प्रथमा विभक्तिः एकवचनम्। अवदत् वदव्यक्तायां वाचि धातुः लङ् लकार प्रथम पुरुषः एकवचनं। कुशः हस्ते यस्य, सः कुशहस्तः। उसके बाद वह तालाब के किनारे नहाया हुआ, हाथ में कुछ घास को बांधा हुआ बोला। भो भो पान्थाः गृह्यतां सुवर्णकङ्कणम् इदमिति। भो अव्ययः, पान्थाः अकारान्तः पुल्लिङ्गः पान्थ शब्दः संबोधन प्रथमा विभक्तिः बहुवचनं। गृह्यतां गृहुः ग्रहणे धातुः लोट् लकार प्रथम पुरुषः एकवचनं। सुवर्णकङ्कणम् अकारान्तः नपुंसकलिंग सुवर्णकङ्कण शब्दः प्रथमा विभक्तिः एकवचनम्। इदं सर्वनाम नपुंसकलिंग इदं शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। हे पथिकों, इस सुवर्ण कंकण को स्वीकार करो, ऐसा। तदाकर्ण्य कश्चित् लोभाकृष्टः पथिको अचिन्तयत्। तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनम्। आकर्ण्य अव्ययः, कश्चित् अव्ययः, लोभाकृष्टः अकारान्तः पुल्लिङ्गः लोभाकृष्ट शब्दः प्रथमा विभक्तिः एकवचनं। पथिकः अकारान्तः पुल्लिङ्गः पथिक शब्दः प्रथमा विभक्तिः एकवचनम्। अचिन्तयत् चिति संज्ञाने धातुः लङ् लकार प्रथम पुरुषः एकवचनं। कश्चित् विशेषणं लोभाकृष्टः विशेष्यः। लोभाकृष्टः विशेषणं पथिकः विशेष्यः।
उसको सुनकर कोई लोभाकृष्ट पथिक ने सोचा, अहो परममे भाग्यम इति। अहो अव्ययः परमम् अकारान्तः नपुंसकलिंग परमशब्दः प्रथमा विभक्तिः एकवचनं मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं भाग्यम् अकारान्तः नपुंसकलिंग भाग्यशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। परमं विशेषणं भाग्यं विशेष्यः। ओहो मेरा परम भाग्य है। प्रकाशं स ब्रूते प्रकाशम अकारान्तः पुल्लिंगः प्रकाश शब्दः द्वितीया विभक्तिः एकवचनं सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं ब्रूते ब्रूयि व्यक्तायां वाचे धातुः लट् लकार प्रथम पुरुषः एकवचनं। स्पष्टीकरण के लिए वह बोलता है, कुत्र रे व्याघ्र तव कंकणम इति। कुत्र अव्ययः, रे अव्ययः, व्याघ्रः अकारान्तः पुल्लिंगः व्याघ्र शब्दः प्रथमा विभक्तिः एकवचनं तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं कंकणम अकारान्तः नपुंसकलिंग कंकण शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। हे व्याघ्र तुम्हारा कंकण कहाँ है, ऐसा। व्याघ्रो हस्तं प्रसार्य तददर्शयत्। व्याघ्र अकारान्तः पुल्लिंगः व्याघ्र शब्दः प्रथमा विभक्तिः एकवचनं हस्तम् अकारान्तः पुल्लिंगः हस्तशब्दः द्वितीया विभक्तिः एकवचनं प्रसार्य अव्ययः। तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं अदर्शयत्। दर्शी धातुः लङ् लकार प्रथम पुरुषः एकवचनं। बाघ हाथ फैलाकर उसको दिखाया। पांथो वदत् पांथा अकारान्तः पुल्लिंगः पांथ शब्दः प्रथमा विभक्तिः एकवचनं अवदत्। वद व्यक्तायां वाची धातुः लङ् लकार प्रथम पुरुषः एकवचनं। पथिक ने बोला, कथम मारात्मके त्वयि विश्वासः कर्तव्यः। कथम अव्ययः, मारात्मके अकारान्तः पुल्लिंगः मारात्मक शब्दः सप्तमे विभक्तिः एकवचनं त्वयि सर्वनाम युष्मत् शब्दः सप्तमे विभक्तिः एकवचनं विश्वासः अकारान्तः पुल्लिंगः विश्वास शब्दः प्रथमा विभक्तिः एकवचनं कर्तव्यः अकारान्तः पुल्लिंगः कर्तव्य शब्दः प्रथमा विभक्तिः एकवचनं। मारात्मके विशेषणं त्वयि विशेष्यः, कर्तव्यः विशेषणं विश्वासः विशेष्यः। मारने वाले तुझ पर कैसे विश्वास किया जाना चाहिए। नेच्छामि तव समीपमागन्तुं न अव्ययः इच्छामि इषु इच्छायां धातुः लट्लकार उत्तम पुरुषः एकवचनं तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं समीपम् अकारान्तः नपुंसकलिंग समीप शब्दः द्वितीया विभक्तिः एकवचनं आगन्तुम् अव्ययः। तेरे समीप नहीं आना चाहता हूँ। व्याघ्रः प्रत्यभाषत। व्याघ्रः अकारान्तः पुल्लिंगः व्याघ्र शब्दः प्रथमा विभक्तिः एकवचनं प्रत्यभाषत। प्रतिपूर्वक भाषा व्यक्तायां वाची धातुः लङ् लकार प्रथम पुरुषः एकवचनं। बाघ ने प्रत्युत्तर दिया, शृणुरे पांथ। शृणु श्रु श्रवणे धातुः लोट् लकार मध्यम पुरुषः एकवचनं रे अव्ययः पांथ अकारान्तः पुल्लिंगः पांथ शब्दः संबोधन प्रथमा विभक्तिः एकवचनं। हे पथिक सुनो, अति दुर्वृत्त आसम प्रागहम यौवने। अति दुर्वृत्तः अकारान्तः पुल्लिंगः अति दुर्वृत्त शब्दः प्रथमा विभक्तिः एकवचनं आसम असभुवि धातुः लङ् लकार उत्तम पुरुषः एकवचनं प्राक् अव्ययः। अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं यौवने अकारान्तः नपुंसकलिंग यौवन शब्दः सप्तमी विभक्तिः एकवचनं। मैं पहले युवावस्था में बहुत दुष्टाचारी था। अकरवं च बहूनां मृगाणां मनुजानां च वधम्। अकरवं डुक्रिय करणे धातुः लङ् लकार उत्तम पुरुषः एकवचनं च अव्ययः बहूनाम् उकारान्तः पुल्लिंगः बहुशब्दः षष्ठी विभक्तिः बहुवचनं मृगाणाम्
अकारान्तः पुल्लिङ्गः मृगशब्दः षष्ठी विभक्तिः बहुवचनं मनुजानाम् अकारान्तः पुल्लिङ्गः मनुजशब्दः षष्ठी विभक्तिः बहुवचनं च अव्ययः वधम् अकारान्तः नपुंसकलिङ्ग वधशब्दः द्वितीया विभक्तिः एकवचनं बहूनां विशेषणं मृगाणां मनुजानां विशेष्यौ। और मैंने बहुत सारे पशुओं और मनुष्यों का वध किया। तेन पापाचरणेन मृता मे पुत्रा दाराश्च। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं पापाचरणेन अकारान्तः नपुंसकलिंग पापाचरण शब्दः तृतीया विभक्तिः एकवचनं मृताः अकारान्तः पुल्लिङ्गः मृतशब्दः प्रथमा विभक्तिः बहुवचनं मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं पुत्राः अकारान्तः पुल्लिङ्गः पुत्रशब्दः प्रथमा विभक्तिः बहुवचनं दाराः आकारान्तः पुल्लिङ्गः दारा शब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः। तेन विशेषणं पापाचरणेन विशेष्यः। पापस्य आचरणं पापाचरणं तेन पापाचरणेन। उस पापाचरण से मेरे पुत्र और पत्नी मारे गए। वंशहीनश्चाहम अभवम् वंशहीनः अकारान्तः पुल्लिङ्गः वंशहीन शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् अभवम् भूसत्तायां धातुः लङ् लकार उत्तमपुरुषः एकवचनं वंशेन हीनः वंशहीनः और मैं वंशहीन हो गया हूँ। ततः केनचित् धार्मिकेण एवं उपादिष्टः अहं यत् दानधर्मादिकं चरतु भवान् इति। ततः अव्ययः केनचित् अव्ययः धार्मिकेण अकारान्तः पुल्लिङ्गः धार्मिकशब्दः तृतीया विभक्तिः एकवचनम् एवं अव्ययः उपादिष्टः अकारान्तः पुल्लिङ्गः उपादिष्टशब्दः प्रथमा विभक्तिः एकवचनम् अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं यत् अव्ययः दानधर्मादिकम् अकारान्तः नपुंसकलिङ्ग दानधर्मादिकशब्दः द्वितीया विभक्तिः एकवचनं चरतु चरभक्षणे धातुः चरगतिभक्षणयोः धातुः लोट्लकार प्रथमपुरुषः एकवचनं भवान् सर्वनाम पुल्लिङ्ग भवतु शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। केनचित् विशेषणं धार्मिकेन विशेष्यः। दानं च धर्मश्च दानधर्मौ आदि येषां ते दानधर्मादयः स्वार्थे कन् प्रत्ययः दानधर्मादिकं तत् दानधर्मादिकम्। उसके बाद किसी धार्मिक के द्वारा मैं ऐसा उपदिष्ट हुआ हूँ कि आप दान धर्मादि को करो। तस्य उपदेशात् इदानीम् अहं साध्वाचारः संजातोऽस्मि। तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनम् उपदेशात् अकारान्तः पुल्लिङ्गः उपदेशशब्दः पंचमी विभक्तिः एकवचनम् इदानीम् अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं साध्वाचारः अकारान्तः पुल्लिङ्गः साध्वाचारशब्दः प्रथमा विभक्तिः एकवचनं संज्ञातः अकारान्तः पुल्लिङ्गः संज्ञातशब्दः प्रथमा विभक्तिः एकवचनम् अस्मि असभुवि धातुः लट्लकार उत्तमपुरुषः एकवचनं। साधु आचारः यस्य सह साध्वाचारः उसके उपदेश से मैं अब सदाचारी हो गया हूँ। गलितं में नखदन्तं धावनेप्यसमर्थोऽहम् गलितम् अकारान्तः नपुंसकलिङ्ग गलितशब्दः प्रथमा विभक्तिः एकवचनं मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं नखदन्तम् अकारान्तः नपुंसकलिङ्ग नखदन्तशब्दः प्रथमा विभक्तिः एकवचनं धावने अकारान्तः नपुंसकलिङ्ग धावनशब्दः सप्तमी विभक्तिः एकवचनम् अपि अव्ययः असमर्थः
अकारान्तः पुल्लिङ्गः असमर्थशब्दः प्रथमा विभक्तिः एकवचनम्। अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम्। गलितं विशेषणं नखदन्तं विशेष्यः। नखाश्च दन्ताश्च नखदन्तं। मेरे नाखून और दांत गल गए हैं और मैं दौड़ने में भी असमर्थ हूँ। कथम अधुनाप्यहं न विश्वासभूमिः। कथम अव्ययः, अधुना अव्ययः, अपि अव्ययः, अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं, न अव्ययः विश्वासभूमिः। इकारान्तः पुल्लिङ्गः विश्वासभूमिशब्दः प्रथमा विभक्तिः एकवचनम्। कैसे अब भी मैं विश्वास के योग्य नहीं। मम चेदृशो लोभविरहः येन हस्तगतमपि सुवर्णकङ्कणं यस्मै कस्मैचित् दातुमिच्छामि। मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं, च अव्ययः ईदृशः अकारान्तः पुल्लिङ्गः ईदृशशब्दः प्रथमा विभक्तिः एकवचनं। लोभविरहः अकारान्तः पुल्लिङ्गः लोभविरहः शब्दः प्रथमा विभक्तिः एकवचनं। येन सर्वनाम पुल्लिङ्ग यत् शब्दः तृतीया विभक्तिः एकवचनं। हस्तगतम् अकारान्तः नपुंसकलिङ्ग हस्तगतशब्दः द्वितीया विभक्तिः एकवचनम्। अपि अव्ययः सुवर्णकङ्कणम् अकारान्तः नपुंसकलिङ्ग सुवर्णकङ्कणशब्दः द्वितीया विभक्तिः एकवचनं। यस्मै सर्वनाम पुल्लिङ्ग यत् शब्दः चतुर्थी विभक्तिः एकवचनं। कस्मैचित् अव्ययः दातुम् अव्ययः। इच्छामि इषु इच्छायां धातुः लट्लकार उत्तमपुरुषः एकवचनम्। हस्तगतं विशेषणं सुवर्णकङ्कणं विशेष्यः। लोभेन विरहः लोभविरहः। मैं इस प्रकार लोभ से विरक्त हो गया हूँ जिससे मैं हाथ में आए हुए सुवर्ण कंकण को भी जिस किसी को देना चाहता हूँ। तथापि व्याघ्रो मानुषं खादति इति दुर्निवारो लोकापवादः। तथा अव्ययः अपि अव्ययः व्याघ्रः अकारान्तः पुल्लिङ्गः व्याघ्रशब्दः प्रथमा विभक्तिः एकवचनं। मानुषम् अकारान्तः पुल्लिङ्गः मानुषशब्दः द्वितीया विभक्तिः एकवचनं। खादति खाद्रिभक्षिणे धातुः लट्लकार प्रथमपुरुषः एकवचनम् इति अव्ययः। दुर्निवारः अकारान्तः पुल्लिङ्गः दुर्निवारशब्दः प्रथमा विभक्तिः एकवचनं। लोकापवादः अकारान्तः पुल्लिङ्गः लोकापवादशब्दः प्रथमा विभक्तिः एकवचनं। दुर्निवारः विशेषणं लोकापवादः विशेष्यः। दुःखेन निवारयितुं शक्यम् इति दुर्निवारः। लोके अपवादः लोकापवादः। फिर भी बाघ मनुष्य को खाता है ऐसा नहीं हटाए जा सकने वाला लोकापवाद है। मया धर्मशास्त्राणि अधीतानि। मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं। धर्मशास्त्राणि अकारान्तः नपुंसकलिङ्ग धर्मशास्त्रशब्दः द्वितीया विभक्तिः बहुवचनम्। अधीतानि अकारान्तः नपुंसकलिङ्ग मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं। धर्मशास्त्राणि अकारान्तः नपुंसकलिङ्ग धर्मशास्त्रशब्दः प्रथमा विभक्तिः बहुवचनम्। अधीतानि अकारान्तः नपुंसकलिङ्ग अधीत शब्दः प्रथमा विभक्तिः बहुवचनम्। मेरे द्वारा धर्मशास्त्र पढ़े गए। त्वं चातीव दुर्गतस्तेन तुभ्यमिदं दातुं सयत्नोऽहम्। त्वं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः अतीव अव्ययः। दुर्गतः अकारान्तः पुल्लिङ्गः दुर्गतशब्दः प्रथमा विभक्तिः एकवचनं। तेन सर्वनाम नपुंसकलिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं। तुभ्यं सर्वनाम युष्मत् शब्दः चतुर्थी विभक्तिः एकवचनम्। इदं सर्वनाम नपुंसकलिङ्ग इदं शब्दः द्वितीया विभक्तिः एकवचनं। दातुम् अव्ययः सयत्नः अकारान्तः पुल्लिङ्गः सयत्नशब्दः प्रथमा विभक्तिः एकवचनम्। अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम्।
और तुम बहुत गरीब हो, उससे तुझे इसको देना चाहता हूँ। तदत्र तडागे स्नात्वा गृहाण इदं कांचन वलयमिति। तत् अव्ययः अत्र अव्ययः तडागे अकारान्तः पुल्लिङ्गः तडागशब्दः सप्तमी विभक्तिः एकवचनं स्नात्वा अव्ययः गृहाण गृहु ग्रहणे धातुः लोट् लकार मध्यमपुरुषः एकवचनम् इदं सर्वनाम नपुंसकलिङ्ग इदं शब्दः द्वितीया विभक्तिः एकवचनं काञ्चन वलयम् अकारान्तः नपुंसकलिङ्ग काञ्चन वलय शब्दः द्वितीया विभक्तिः एकवचनम् इति अव्ययः। तो यहाँ तालाब में स्नान करके इस सोने के कंकण को स्वीकार करो। शार्दूलस्य इदं वचनं श्रुत्वा स द्रव्यलुब्धो अचिन्तयत्। शार्दूलस्य अकारान्तः पुल्लिङ्गः शार्दूलशब्दः षष्ठी विभक्तिः एकवचनम् इदं सर्वनाम नपुंसकलिङ्ग इदं शब्दः द्वितीया विभक्तिः एकवचनं वचनम् अकारान्तः नपुंसकलिङ्ग वचनशब्दः द्वितीया विभक्तिः एकवचनं श्रुत्वा अव्ययः सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं द्रव्यलुब्धः अकारान्तः पुल्लिङ्गः द्रव्यलुब्धः शब्दः प्रथमा विभक्तिः एकवचनम् अचिन्तयत् चिति संजाने धातुः लङ्लकार प्रथमपुरुषः एकवचनम् इदं विशेषणं वचनं विशेष्यः सह विशेषणं द्रव्यलुब्धः विशेष्य। बाघ के इस वचन को सुनकर वह धन का लोभी सोचा, अहो सुवृत्तोऽयं वन्यः पशुः। अहो अव्ययः सुवृत्तः अकारान्तः पुल्लिङ्गः सुवृत्त शब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं वन्यः अकारान्तः पुल्लिङ्गः वन्य शब्दः प्रथमा विभक्तिः एकवचनं पशुः उकारान्तः पुल्लिङ्गः पशु शब्दः प्रथमा विभक्तिः एकवचनं सुवृत्तः अयं वन्यः विशेषणानि पशुः विशेष्यः। सुष्ठु वृत्तं यस्य सः सुवृत्तः। वने भवः वन्यः। ओहो यह वन्य पशु सदाचारी है। सत्यमेव पश्चात्तापात् दग्धमस्य दुष्कृतं। सत्यम अकारान्तः नपुंसकलिङ्ग सत्य शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः पश्चात्तापात् अकारान्तः पुल्लिङ्गः पश्चात्ताप शब्दः पंचमी विभक्तिः एकवचनं दग्धम् अकारान्तः नपुंसकलिङ्ग दग्ध शब्दः प्रथमा विभक्तिः एकवचनम् अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं दुष्कृतम् अकारान्तः नपुंसकलिङ्ग दुष्कृत शब्दः प्रथमा विभक्तिः एकवचनं सत्य ही पश्चाताप से इसके दुष्कृत नष्ट हो गए हैं। तेन असौ धार्मिकः संभूतः। तेन सर्वनाम नपुंसकलिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं धार्मिकः अकारान्तः पुल्लिङ्गः धार्मिक शब्दः प्रथमा विभक्तिः एकवचनं संभूतः अकारान्तः पुल्लिङ्गः संभूत शब्दः प्रथमा विभक्तिः एकवचनं उससे वह धार्मिक हो गया है। गलितं चास्य नखदन्तं। गलितं अकारान्तः नपुंसकलिङ्ग गलित शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं नखदन्तम् अकारान्तः नपुंसकलिङ्ग नखदन्त शब्दः प्रथमा विभक्तिः एकवचनं गलितं विशेषणं नखदन्तं विशेष्यः और इसके नाखून और दांत गल गए हैं। तस्मादिच्छन्नपि मां व्यापादयितुं न शक्नोत्येष इति। तस्मात् सर्वनाम नपुंसकलिङ्ग तत् शब्दः पंचमी विभक्तिः एकवचनं इच्छन् तकारान्तः पुल्लिङ्गः इच्छत् शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः मां सर्वनाम अस्मत् शब्दः द्वितीया विभक्तिः एकवचनं व्यापादयितुम् अव्ययः न अव्ययः शक्नोति शक्लृ शक्तौ धातुः लट्लकार प्रथमपुरुषः एकवचनं एषः
सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। उसीलिए यह चाहता हुआ भी मुझे मार नहीं सकता है। ततः व्याघ्रस्य वचसि प्रतीतः यावदसौ कृपणः लोभात् तल्वलं स्नातुं प्राविशत् तावन्निमग्नो भवन् महापङ्के। ततः अव्ययः व्याघ्रस्य अकारान्तः पुल्लिङ्गः व्याघ्रशब्दः षष्ठी विभक्तिः एकवचनं वचसि सकारान्तः नपुंसकलिङ्गः वचस् शब्दः सप्तमी विभक्तिः एकवचनं प्रतीतः अकारान्तः पुल्लिङ्गः प्रतीतशब्दः प्रथमा विभक्तिः एकवचनं यावत् अव्ययः असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं कृपणः अकारान्तः पुल्लिङ्गः कृपणशब्दः प्रथमा विभक्तिः एकवचनं लोभात् अकारान्तः पुल्लिङ्गः लोभशब्दः पञ्चमी विभक्तिः एकवचनं पल्वलम् अकारान्तः पुल्लिङ्गः पल्वलशब्दः द्वितीया विभक्तिः एकवचनं स्नातुम् अव्ययः प्राविशत् प्रपूर्वक विषप्रवेशने धातुः लङ्लकार प्रथमपुरुषः एकवचनं तावत् अव्ययः निमग्नः अकारान्तः पुल्लिङ्गः निमग्नशब्दः प्रथमा विभक्तिः एकवचनम् अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं महापङ्के अकारान्तः पुल्लिङ्गः महापङ्कशब्दः सप्तमी विभक्तिः एकवचनम् असौ विशेषणं कृपणः विशेष्यः। उसके बाद बाघ के वचन में विश्वास किया हुआ वह अभागा जैसे ही लोभ से तालाब में स्नान करने के लिए प्रविष्ट हुआ वैसे ही कीचड़ में धंस गया। तम पंके पतितं वीक्ष्य व्याघ्रो वदत् तम सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं पंके अकारान्तः पुल्लिंगः पंकशब्दः सप्तमी विभक्तिः एकवचनं पतितम् अकारान्तः पुल्लिंगः पतितशब्दः द्वितीया विभक्तिः एकवचनं वीक्ष्य अव्ययः व्याघ्रः अकारान्तः पुल्लिंगः व्याघ्रशब्दः प्रथमा विभक्तिः एकवचनं अवदत् वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। उसको कीचड़ में गिरे हुए देखकर बाघ बोला, अहह महापंके पतितोसि। अहह अव्ययः महापंके अकारान्तः पुल्लिंगः महापंकशब्दः सप्तमी विभक्तिः एकवचनं पतितः अकारान्तः पुल्लिंगः पतितशब्दः प्रथमा विभक्तिः एकवचनम् असि असभुवि धातुः लट्लकार मध्यमपुरुषः एकवचनम्। महान् चासो पंकश्च महापंकः तस्मिन् महापंके। ओहो कीचड़ में गिरे हुए हो, अतस्त्वाम अहम उद्धरामि। अतः अव्ययः त्वाम सर्वनाम युष्मत् शब्दः द्वितीया विभक्तिः एकवचनम् अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् उद्धरामि उत्पूर्वक ह्री हरणे धातुः लट्लकार उत्तमपुरुषः एकवचनम्। इसीलिए मैं तुम्हें उठाता हूँ। इत्युक्त्वा शनैः शनैः उपगम्य स तं व्यापादयत् इति अव्ययः उक्त्वा अव्ययः शनैः अव्ययः उपगम्य अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं व्यापादयत् वि आंग पूर्वक पत्लरी गतौ धातुः लंग लकार प्रथम पुरुषः एकवचनम्। ऐसा कहकर वह धीरे धीरे उसके पास जाकर उसको खाया। कंकणस्य तु लोभेन मग्नः पंकेषु दुस्तरे पान्थो व्याघ्रेण संप्राप्तः स्वभावो दुरतिक्रमः। कंकणस्य अकारान्तः नपुंसकलिंग कंकण शब्दः षष्ठी विभक्तिः एकवचनं तु अव्ययः लोभेन अकारान्तः पुल्लिंगः लोभशब्दः तृतीया विभक्तिः एकवचनं मग्नः अकारान्तः पुल्लिंगः मग्नशब्दः प्रथमा विभक्तिः एकवचनं पंके अकारान्तः पुल्लिंगः पंकशब्दः सप्तमी विभक्तिः एकवचनं सुदुस्तरे अकारान्तः पुल्लिंगः सुदुस्तरशब्दः सप्तमी विभक्ति एकवचनं पान्थ अकारान्तः पुल्लिंगः पान्थशब्दः प्रथमा विभक्तिः एकवचनं व्याघ्रेण अकारान्तः पुल्लिंगः व्याघ्रशब्दः तृतीया विभक्तिः एकवचनं संप्राप्तः अकारान्तः पुल्लिंगः संप्राप्तशब्दः प्रथमा विभक्तिः
एकवचनं स्वभावः। अकारान्तः पुल्लिङ्गः स्वभावशब्दः प्रथमा विभक्तिः एकवचनं दुरतिक्रमः। अकारान्तः पुल्लिङ्गः दुरतिक्रमशब्दः प्रथमा विभक्तिः एकवचनं। सुदुस्तरे विशेषणं पङ्के विशेष्यः। दुरतिक्रमः विशेषणं स्वभावः विशेष्यः। सुष्ठुदुस्तरः सुदुस्तरः तस्मिन् सुदुस्तरे। दुःखेन अतिक्रम्यते असौ इति दुरतिक्रमः। कंकड़ के लोभ से भयंकर कीचड़ में फंसा हुआ पथिक व्याघ्र के द्वारा प्राप्त किया गया, क्योंकि स्वभाव बहुत कठिनता से बदला जा सकने वाला होता है। इति चतुर्थः पाठः।